हरि ओम नारायण हरिशरणम। प्रस्तुत स्तोत्र जो प्रकृष्ट नंदनोक्तागम तंत्र से लिया गया है, यह महाकाल सहस्रनाम स्तोत्र है। द्वापर युग के अंत में जब भगवान विष्णु ने इस धराधाम पर यदुवंश में वसुदेव जी और देवकी के पुत्र के रूप में श्री कृष्ण अवतार ग्रहण किया, तो कंस के उद्धार के बाद उज्जैन अर्थात अवंतिका नगरी में स्थित सांदीपनी नामक मुनि के आश्रम में शिक्षा ग्रहण करने की लीला की। उसी गुरुकुल में निवास करते समय सुधामय नामक ब्राह्मण के पुत्र सुदामा जी भगवान श्री कृष्ण के अभिन्न मित्र बन गए और सुदामा जी के ही अनुरोध पर भगवान श्री कृष्ण ने यह महाकाल सहस्रनाम का उपदेश उन्हें दिया था। सूत जी एवं ऋषिगणों के मध्य हुए संवाद के आधार पर वर्णित फलश्रुति के अनुसार यह स्तोत्र सभी प्रकार के पापों का नाश करने में समर्थ है। जो व्यक्ति प्रतिदिन इसका एक बार पाठ करता है, उसे इस संसार के हर सत्य की जानकारी होती है। जो 2 बार प्रतिदिन पाठ करता है, धीरे धीरे करके संपूर्ण संसार के प्रति उसके लिए वशीकरण सिद्धि की निष्ठा स्थापित की जाती है, अर्थात वह वशीकरण कर सकता है। 3 बार पढ़ने वाला व्यक्ति धन धान्य इत्यादि से युक्त हो जाता है। इसी प्रकार से यदि व्यक्ति प्रतिदिन सुबह, दोपहर और शाम को एक बार 30 दिन तक बरगद के पेड़ के नीचे बैठकर या तुलसी के पास बैठकर या भगवान विष्णु या शिव के मंदिर में बैठकर या पीपल इत्यादि के नीचे बैठकर शांत शुद्ध शरीर और मन के साथ उचित उद्देश्य और उचित धर्म सम्मत इच्छा की पूर्ति के लिए इस स्तोत्र का पाठ करता है, सुबह, दोपहर, शाम तीनों समय 30 दिन तक, तो उसको अपने अभिष्ट वस्तु की प्राप्ति अवश्य होती है। जो भी कुछ वह मन में धर्म सम्मत कामना के लिए प्रयत्न करता है, उसकी वह कामना भी अवश्य पूर्ण होती है। इसका शतावृत्ति अनुष्ठान करना अर्थात 100 अथवा 108 पाठ करना, 21 दिन तक प्रतिदिन इस प्रकार से साधना करना व्यक्ति को अत्यंत दुष्कर लक्ष्य की प्राप्ति कराने में भी सहायक होता है। शिवरात्रि के दिन उपवास करके आधी रात को इसका 108 पाठ करने से मन में सोची गई वस्तु की प्राप्ति अवश्य होती है। किसी तीर्थ में, सिद्ध शक्ति पीठ में, पीपल के पेड़ के नीचे एकांत में उचित मानसिकता और विधि के साथ यदि इस महाकाल सहस्रनाम का सहस्रावर्तन अनुष्ठान किया गया, अर्थात 1000 अथवा 1008 बार पाठ किया गया, उसके बाद उसका दशांश अर्थात 100 आवृत्ति से हवन, उसके दशांश अर्थात 10 आवृत्ति से तर्पण और उसका दशांश अर्थात 1 आवृत्ति से मार्जन करने से मनुष्य को हर प्रकार की सिद्धि प्राप्त होती है। ओम श्री महाकाल सहस्रनाम स्तोत्रम। ऋषिरुवाच महाकाल सहस्रं तो श्रोतुमिच्छामि सुव्रत, कथयस्व प्रसादेन शिष्याय वक्तुमर्हसि। सूत उवाच सुधामयः सुतः श्रीमान् सुदामा नाम वै द्विजः, तेन गोपीपतिः कृष्णो विद्यामभ्यसितुं गतः। सांदीपनान्तिके वन्त्यां गतौ तौ पठनार्थिनौ
चतुःषष्टिः कलाः सर्वाः कृता विद्याश्चतुर्दश। एकदा प्राह कृष्णं स सुदामा द्विजसत्तमः। सुदामोवाच महाकालं प्रति बिल्वं केन मन्त्रेण वार्पणं करोमि वद मे कृष्ण कृपया सात्वतां पते। श्रीकृष्ण उवाच शृणु मित्र महाप्राज्ञ कथयामि तवाग्रतः। सहस्रं कालकालस्य महाकालस्य वै द्विज सुगोप्यं सर्वदा विप्र भक्ताया भासितं मया। कुरु बिल्वार्पणं तेन येन त्वं विन्दते सुखं। सहस्रस्यास्य ऋष्योऽहं छन्दोऽनुष्टुप् तथैव च। देवः प्रोक्तो महाकालो विनियोगश्च सिद्धये। संकल्प्येवं ततोऽध्यायेन् महाकालविभुं मुदा। विनियोगः हरिः ओम्। अस्य श्रीमहाकाल सहस्रनामस्तोत्र महामन्त्रस्य श्रीकृष्ण भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीमहाकालः परमात्मा देवता। श्रीमहाकालप्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानं कुङ्कुमागरुकस्तूरी केशरेण विवर्चितं नानापुष्पस्रजालङ्कृत बिल्वमौलिदलान्वितं। पुरो नन्दिस्थितो वामे गिरिराजकुमारिका ब्राह्मणैरावृतं नित्यं महाकालमहं भजे। श्रीमहाकालसहस्रनामस्तोत्रम्। ॐ महाकालो महारूपो महादेवो महेश्वरः महाप्राज्ञो महाशम्भुर्महेशो मोहभञ्जनः। माम्यो मन्मथहन्ता च मोहनो मृत्युनाशनः। माम्यदो माधवो मोक्षो मोक्षदो मरणापहा। मुहूर्तो मुनिवन्द्यश्च मनुरूपो मनुर्मनुः। मन्मथारिर्महाप्राज्ञो मनोनन्दो ममत्वः। मुनीशो मुनिकर्ता च महत्त्वं महदाधिपः। मैनाको मैनकावन्द्यो मध्वरिप्राणवल्लभः। महालयेश्वरो मोक्षो मेघनादेश्वराभिधः। मुक्तीश्वरो महामुक्तो मन्त्रज्ञो मन्त्रकारकः। मंगलो मंगलाधीशो मध्यदेशपतिर्महान्। मागधो मन्मथो मत्तो मातंगो मालतीपतिः। माथुरो मथुरानाथो मालवाधीशमन्युपः। मारुतिर्मीनपो मौनो मार्कण्डो मण्डलं मृडः। मधुप्रियो मधुस्नायी मिष्टभोजी मृणालधृक्। मञ्जुलो मल्लमोदज्ञो मोदकृन्मोददायकः। मुक्तिदो मुक्तरूपश्च मुक्तमालाविभूषितः। मृकण्डो मोदपो मोदो मोदकाशनकारकः। यज्ञो यज्ञपतिर्यज्ञो यज्ञेशो यज्ञनाशनः। यज्ञतेजायसो योगी योगीशो योगदायकः। यतिरूपो याज्ञवल्क्यो यज्ञकृद्यज्ञलुप्तः। यज्ञभृद्यज्ञः यज्ञो यज्ञभुग्यज्ञसाधकः। यज्ञाङ्गो यज्ञहोता च यज्वानो यजनो यतिः। यशः प्रदो यशः कर्ता यशो यज्ञोपवेतधृक्। यज्ञसेनो याज्ञिकश्च यशोदावरदायकः। यमेशो यमकर्ता च यमदूतनिवारणः। याचको यमुनाक्रीडो याज्ञसेनीहितप्रदः। यवप्रियो यवरूपो
यवनान्तो यवीयवः ऋग्वेदो रोगहन्ता च रन्ति देवो रणाग्रणिः रैवतो रैवताधीशो रैवतेश्वरसंज्ञकः रामेश्वरो रकारश्च रामप्रियो रमाप्रियः रणीरणहरो रक्षो रक्षको ऋणहारकः रक्षिता राजरूपोराट् रवो रूपो रजप्रदः रामचन्द्रप्रियो राजा रक्षोघ्नो राक्षसाधिपः राक्षसान् वरदो रामो राक्षसान्तकरो रथी रथप्रियो रथस्थायी रथहारकः रावणप्रियकृद्राव स्वरूपश्च ऋतुरजः रतिवरप्रदाता च रन्तिदेववरप्रदः राजधानी प्रदो रेतो रेवाभञ्जो रविरजी ऋत्विजो रसकर्ता च रसज्ञो रसदायकः रुद्रो रुद्राक्षधृग्रौद्रो रत्नो रत्नैर्विभूषितः रूपेश्वरो रमापूज्यो रुरुराज्यस्थलेश्वरः लक्षो लक्षपतिर्लिङ्गो लड्डुको लड्डुकप्रियः लीलाम्बरधरो लाभो लाभदो लाभकृत् सदा लज्जारक्षो लघुरूपो लेखको लेखकप्रियः लाङ्गलो लवणाब्धीशो लक्ष्मीपूजितरक्षकः लोकपालेश्वरो लम्पो लङ्केशो लम्पकेश्वरः वह्निनेत्रो वराङ्गश्च वसुरूपो वसुप्रदः वरेण्यो वरदो वेदो वेदाङ्गपारगः वृद्धकालेश्वरो वृद्धो विभवो विभवप्रदः वेणुगीतप्रियो वैद्यो वाराणसी स्थितः सदा विश्वेशो विश्वकर्ता च विश्वनाथो विनायकः वेदज्ञो वर्णकृद्वर्णी वर्णाश्रमफलप्रदः विश्ववन्द्यो विश्ववेत्ता विश्वावसुर्विभावसुः वित्तरूपो वित्तकर्ता वित्तदो विश्वभावनः विश्वात्मा वैश्वदेवश्च वनेशो वनपालकः वनवासी वृषस्थायी वृषभो वृषभप्रियः बिल्वीदलप्रियो बिल्वो विशालनेत्रसंस्थितः वृषभध्वजो वृषाधीशो वृषभेशो वृषप्रियः बिल्वेश्वरो वरो वीरो वीरेशश्च वनेश्वरः विभूतिभूषितो वेण्यो व्यालयज्ञोपवीतकः विश्वेश्वरो वरानन्दो वटरूपो वटेश्वरः सर्वेशः सत्त्वः सारङ्गो सत्त्वरूपः सनातनः सद्वन्द्यः सच्चिदानन्दः सदानन्दः शिवप्रियः शिवदः शिवकृद्साम्बः शशिशेखरशोभनः शरण्यः सुखदः सेव्यः शतानन्दवरप्रदः सात्विकः सात्वतः शम्भुः शङ्करः सर्वगः शिवः सेवाफलप्रदाता च सेवकप्रतिपालकः शत्रुघ्नः सामगः शौरिः सेनानिः शर्वरीप्रियः श्मशानी स्कन्दसद्वेदः सदासुरसरित्प्रियः सुदर्शनधरः शुद्धः सर्वसौभाग्यदायकः सौभाग्यः सुभगः सूरः सूर्यः सारङ्गमुक्तिदः सप्तस्वरश्च सप्ताश्वः सप्त सप्तर्षिपूजितः शितिकण्ठः शिवाधीशः सङ्गमः सङ्गमेश्वरः सोमेशः सोमतीर्थेशः सर्पधृक् स्वर्णकारकः स्वर्णजा
कालेश्वरः सिद्धः सिद्धेशः सिद्धिदायकः सर्वसाक्षी सर्वरूपः सर्वज्ञः शास्त्रसंस्कृतः सौभाग्येश्वर सिंहस्थः शिवेशः सिंहकेश्वरः शूलेश्वरः सुखानन्दः सहस्रधेनुकेश्वरः स्यनन्दस्थः सुराधीशः सनकाद्यर्चितः सुधी षडुर्मिः षडसुचक्रज्ञः षट्चक्रकविभेदकः षडाननः षडङ्गजः षड्रसज्ञः षडाननः हरो हंसो तारातिर्हिरण्यो हाटकेश्वरः हेरम्बो हवनो होता हयरूपो हयप्रदः हस्तिदो हस्तित्वग्धारी हाहाहूहू वरप्रदः हव्यहोम हविष्यान्नो हाटकेशो हविःप्रियः हिरण्यरेता हंसज्ञो हिरण्यो हाटकेश्वरः हनुमदीशो हरो हरसो हरसिद्धिपीठकः हैमो हैमालयो हुः हाहा हेतुर्हठो हठी छत्रः छत्रप्रदः छत्री क्षेत्रज्ञः क्षेत्रनायकः क्षेमः क्षेमप्रदाता च क्षान्तिकृत् क्षान्तिवर्धनः क्षीरार्णवः क्षीरभोक्ता क्षिप्राकुलपतेः पतिः क्षुद्ररसप्रियः क्षीरः क्षिप्रसिद्धिप्रदः सदा ज्ञानो ज्ञानप्रदो ज्ञेयो ज्ञानातीतो ज्ञपोज्ञयः ज्ञानरूपो ज्ञानगम्यो ज्ञानी ज्ञानवतांवरः अजो ह्यनन्तश्चाव्यक्त आद्य आनन्ददायकः अकथ आत्मा ह्यानन्दश्चाजेयो ह्यज आत्मभुः आद्यरूपो ह्यरिच्छेत्ता नाम यश्चाप्यलौकिकः अतिरूपो ह्यखण्डात्मा चात्मज्ञानरतः सदा आत्मवेत्ता ह्यात्मसाक्षी अनादिश्चान्तरात्मकः आनन्देशो विमुक्तेशश्चालर्केशोऽप्सरेश्वरः आदिकल्पेश्वरोऽगस्त्यश्चाक्रूरेशोऽरुणेश्वरः इडारूप इभच्छेत्ता ईश्वरश्चेन्दिरार्चितः इन्दुरिन्दीवरश्चेस्य ईशानेश्वर ईर्षः इज्य इन्दीवरश्चेभ इक्षुरिक्षुरतप्रियः उमाकान्त उमास्वामी तथो मायाः प्रमोदकृद् उर्वशीवरदोच्चैरुरुतुङ्गधारकः एकरूप एकस्वामी ह्येकात्मा चैकरूपवान् ऐरावत अस्थिरात्मा चैकारैश्वर्यदायकः ओकार ओजःश्वाश्चैव ह्यौखरश्चौखराधिपः औषध्य औषधिज्ञाता ह्योजोद औषधीश्वरः अनन्तो ह्यन्तकश्चान्तो ह्यन्धकासुरसूदनः अच्युतश्चाप्रमेयात्मा अक्षरश्चाश्वदायकः अरिहन्ता ह्यवन्तीशश्चाहि भूषणभृत् सदा अवन्तीपुरवासी च प्यवन्तीपुरपालकः अमरश्चामराधीशो ह्यमरारिविहिंसकः कामः कामकामश्च कामदः करुणाकरः कारुण्यः कमलापूज्यः कपालीकलिनाशनः कामारिकृतकल्लोलः कालिकेशश्च कालजेत् कपिलः कोटितीर्थेशः कल्पान्तः कालः कविः कालेश्वरः कालकर्ता कल्पाब्धिः कल्पवृक्षकः कोटीशः कामधन्वीशः कुशलः कुशलप्रदः किरीटी कुण्डली कुन्ती कवची कर्परप्रियः कर्पूराभः कलादक्षः कलाज्ञः किल्बिषापः कुक्कुटेशः कर्कटेशः
कुलदः कुलपालकः कञ्जाभिलाषी केदारः कुङ्कुमार्चितविग्रहः कुन्दपुष्पप्रियः कञ्जः कामारिः कामदाहकः कृष्णारूपः कृपारूपश्चाथ कृष्णार्चिताङ्घ्रिकः कुण्डः कुण्डेश्वरः काण्वः केशवैः परिपूजितः कामेश्वरः कलानाथः कण्ठेशः कुङ्कुमेश्वरः कम्थडेशः कपालेशः कायावरोहणेश्वरः करभेशः कुटुम्बेशः करकेशः कौशलेश्वरः कोसदः कोसभृत्कोशः कौसेयः कौशिकप्रियः खचरः खचराधीशः खचरेशः खरान्तकः खेचरैः पूजितपदः खेचरी सेवकप्रियः खण्डेश्वरः खड्गरूपः खड्गग्राही खगेश्वरः खेटः खेटप्रियः खण्डः खण्डपालः खलान्तकः खाण्डवः खाण्डवाधीशः खड्गतासङ्गमस्थितः गिरिशो गिरिजाधीशो गजारित्वगविभूषितः गौतमो गिरिराजश्च गङ्गाधरो गुणाकरः गौतमी तटवासी च गालवो गोपतीश्वरः गोकर्णो गोपतिर्गर्वो गजारिर्गरुडप्रियः गङ्गामौलिर्गुणग्राही गारुडी विद्ययायुतः गुरोर्गुरुर्गजारातिर्गोपालो गोमतिप्रियः गुणदो गुणकर्ता च गणेशो गणपूजितः गणको गौरवो गर्गो गन्धर्वेण प्रपूजितः गोरक्षो गुर्विणेत्राता गेहो गेहप्रदायकः गीताध्यायी गयाधीशो गोपतिर्गीतमोहितः गिरातीतो गुणातीतो गङ्गेशो गुह्यकेश्वरः ग्रहो ग्रहपतिर्गम्यो ग्रहपीडानिवारणः घटनादिर्घनाधारो घनेश्वरो घनाकरः घुष्मेश्वरो घनाकारो घनरूपो घनाग्रणिः घण्टेश्वरो घटाधीशो घर्घरो घस्मरापः घुष्मेशो घोषकृद्घोषी घोषाघोषो घनध्वनिः घृतप्रियो घृताब्धीशो घण्टो घण्ट घटोत्कचः घटोत्कचाय वरदो घटजन्मा घटेश्वरः घकारोऽङ्कृतोऽङ्गश्च ङ्कारोऽङ्कृताङ्गजः चराचरश्चिदानन्दश्चिन्मयश्चन्द्रशेखरः चन्द्रेश्वरश्चामरेशश्चामरेण विभूषितः चामरश्चामराधीशश्चराचरपतिश्चरः चमत्कृतश्चन्द्रवर्णश्चर्मभृच्चर्मचामरी चाणक्यश्चर्मधारी च चिरचामरदायकः च्यवनेशश्चरुषश्चारुश्चन्द्रादित्येश्वराभिधः चन्द्रभागाप्रियश्चण्डश्चामरैः परिवेजितः छत्रेश्वरश्छत्रधारी छत्रदश्छलहाच्छली छत्रेशश्छत्रकृच्छत्रे छन्दविच्छन्ददायकः जगन्नाथो जनाधारो जगदीशो जनार्दनः जाह्नवी धृग्जगत्कर्ता जगन्मयो जनाधिपः जीवो जीवप्रदाता च जेताथो जीवनप्रदः जङ्गमश्च जगद्धाता जगत्केन प्रपूजितः जटाधरो जटाजूटे जटिलो जलरोपधृक् जालन्धर शिरश्चेत्ता जलजाङ्घ्रिर्जगत्पतिः जनत्राता जगन्निधिर्जटेश्वरो जलेश्वरः झर्झरो झरणाकारी झुञ्झकृज्झुझहाझरः ञकारश्च ञमोवासी यजनप्रियकारकः
टकारश्च ठकारश्च डामरो डमरुप्रियः दण्डधृग् डमरुहस्तो डाकहृद् डमकेश्वरः ढुण्ढो ढुण्ढेश्वरो ढक्को ढक्कानादप्रियः सदा णकारोणस्वरूपश्च णुणो णिणीणकारणः तन्त्रज्ञस्त्रम्बकस्तन्त्रे तुम्बुरुस्तुलसीप्रियः तोणिरधृक्तदाकारस्ताण्डवी ताण्डवेश्वरः तत्त्वज्ञस्तत्त्वरूपे च तात्विकस्तरणिप्रभः त्रिनेत्रस्तरुणस्तत्त्वस्तकारस्तलवासकृत् तेजस्वी तेजोरूपे च तेजः पुञ्जप्रकाशकः तान्त्रिकस्तन्त्रकर्ता च तन्त्रविद्याप्रकाशकः ताम्ररूपस्तदाकारस्तत्त्वदस्तरणिप्रियः ताम्त्रेयस्तमोहातन्वी तामसस्तामसापः ताम्रस्ताम्रप्रदाता च ताम्रवर्णस्तरुप्रियः तपस्वी तापसी तेजस्तेजोरूपस्थलप्रियः तिलस्तिलप्रदाता च तूलस्थूलप्रदायकः तापीशस्ताम्रपर्णेशस्तिलकस्त्राणकारकः त्रिपुरघ्नस्त्रयातीतस्त्रिलोचनस्त्रिलोकपः त्रिविष्टपेश्वरस्तेजस्त्रिपुरपुरदाहकः तीर्थस्तारापतिस्त्राता ताडिकेशस्तडिज्जवः थकारश्च स्थूलाकारः स्थूलस्थविरस्थानदः स्थाणुस्थायिस्थावरेशस्तम्भः स्थावरपीडः स्थूलरूपस्थितेः कर्ता स्थूलदुःखविनाशनः स्थन्दिलस्थदलस्थाल्यस्थलकृत्थलभृत्स्थले स्थलेश्वरस्थलाकारस्थलाग्रजस्थलेश्वरः दक्षो दक्षहरो द्रव्यो दुन्दुभिवरदायकः देवो देवाग्रजो दानो दानवारिर्दिनेश्वरः देवकृद्देवभृद्दाता दयारूपी दिवस्पतिः दामोदरो दलाधारो दुग्धस्नायी दधिप्रियः देवराजो दिवानाथो देवज्ञो देवताप्रियः देवदेवो दानरूपो दुर्वादलप्रियः सदा दिग्वासादरभोदान्तो दरिद्रघ्नो दिगम्बरः दीनबन्धुर्दुराराध्यो दुरन्तो दुष्टदर्पः दक्षघ्नो दक्षहन्ता च दक्षजामाता देवजित् द्वन्द्वः दुःखः दोग्धा दुर्धरो दुर्धरेश्वरः दानाप्तो दानभृद्दीप्त दीप्तिर्दिव्यो दिवाकरः दम्भः दम्भकृद्दम्भे दक्षजापतिर्दीप्तिमान् धन्वी धनुर्धरो धीरो धान्यकृद्धान्यदायकः धर्माधर्मभृतो धन्यो धर्ममूर्तिर्धनेश्वरः धनदो धुर्जटिर्धान्यो धामदो धार्मिको धनी धर्मराजो धनाधारो धराधरधरापतिः धनुर्विद्याधरो धूर्तो धूलिधूसरविग्रहः धनुषो धनुषाकारो धनुर्धरभृताङ्वरः धरानाथो धराधीशो धनेशो धनदाग्रजः धर्मभृद् धर्मसन्त्राता धर्मरक्षो धनाकरः नर्मदो नर्मदाजातो नर्मदेशो नृपेश्वरः नागभृन्नागलोकेशो नागभूषणभूषितः नागयज्ञोपवीतेयो नगो नागारिपूजितः नान्यो नरवरो नेमो नूपुरो नूपुरेश्वरः नागचण्डेश्वरो नागो नगनाथो नगेश्वरः नीलगङ्गाप्रियो नादो नवनाथो नगाधिपः
पृथुकेशः प्रयागेशः पत्तनेशः पराशरः पुष्पदन्तेश्वरः पुष्पः पिङ्गलेश्वर पूर्वजः पिशाचेशः पन्नगेशः पशुपतीश्वरः प्रियः पार्वतीपूजितः प्राणः प्राणेशः पापनाशनः पार्वतीप्राणनाथश्च प्राणभृत् प्राणजीवनः पुराणः पुरुषः प्राज्ञः प्रेमज्ञः पार्वतीपतिः पुष्करः पुष्कराधीशः पात्रः पात्रैः प्रपूजितः पुत्रदः पुण्यदः पूर्णः पाटाम्बरविभूषितः पद्माक्षः पद्मस्रग्धारी पद्मेन परिशोभितः फणिभृत् फणिनाथश्च फेनिकाभक्षकारकः स्फटिकः फलशुधारी च स्फटिकाभः फलप्रदः बद्रीशो बलरूपश्च बहुभोजी बटुर्बटुः बालखिल्यार्चितो बालो ब्रह्मेशो ब्राह्मणार्चितः ब्राह्मणो ब्रह्मः ब्रह्मा ब्रह्मज्ञो ब्राह्मणप्रियः ब्राह्मणस्थो ब्रह्मरूपो ब्राह्मणपरिपालकः ब्रह्ममूर्तिर्ब्रह्मस्वामी ब्राह्मणैः परिशोभितः ब्राह्मणारिहरो ब्रह्म ब्राह्मणास्यैः प्रतर्पितः भूतेशो भूतनाथश्च भस्माङ्गो भीमविक्रमः भीमो भवहरो भव्यो भैरवो भयभञ्जनः भूतिदो भुवनाधारो भुवनेशो भृगुर्भवः भारतीयो भुजङ्गेशो भास्करो भिन्दिपालधृक् भूतो भयहरो भानुर्भावनो भवनाशनः सहस्रनामभिश्चेतैर्महाकालः प्रसीदतु। ॐ नमो महाकालः प्रसीदतु इति। फलश्रुतिः सूत उवाच इतीदं कीर्तितं तेभ्यो महाकालसहस्रकं पठनात् श्रवणात् सद्यो धूतपापो भवेन्नरः एकवारं पठेन्नित्यं सर्वसत्यं प्रजायते द्विवारं यः पठेत् सत्यं तस्य वश्यं भवेज्जगत् त्रिवारं पठनान्मर्त्यो धनधान्ययुतो भवेत् अतः स्थानविशेषस्य इदानीं पाठफलं शृणु वटमूले पठेन्नित्यम् एकाकी मनुजो यदि त्रिवारं च दिनत्रिंशत् सिद्धिर्भवति सर्वथा। अश्वत्थे तुलसीमूले तीर्थे वा हरिहरालये शुचिर्भूत्वा पठेद् यो हि मनसा चिन्तितं लभेत् यत्र तीर्थोऽस्ति चाश्वत्यो वटो वा द्विजसत्तम स तीर्थः सिद्धिदः सर्व पाठकस्य न संशयः तत्रैकाग्रमना भूत्वा यः पठेच्छुभमानसः यं यं कामं अभिध्यायेत् तं तं प्राप्नोति निश्चितं मनसा चिन्तितं सर्वं महाकालप्रसादतः लभते सकलान् कामान् पठनाच्छ्रवणान्नरः शतावर्तं पठेद् यत्र चिन्तितं लभते ध्रुवं दुस्साध्यः सोऽपि साध्यः स्यात् दिनान्येकोनविंशतेः शिवरात्रिदिने मर्त्य उपवासी जितेन्द्रियः निशामध्ये शतावर्तं पठनाच्चिन्तितं लभेत् सहस्रावर्तनं तत्र तीर्थे ह्यस्वत्थसन्निधौ पठनाद् भुक्तिर्मुक्तिश्च
भवतीह कलौ युगे तद्दशांसः क्रियाद् होमं तद्दशांसं च तर्पणं दशांसं मार्जयेन्मर्त्यः सर्वसिद्धिः प्रजायते गतं राज्यं अवाप्नोति वन्ध्यापुत्रवती भवेत् कुष्ठरोगाः प्रणश्यन्ति दिव्यदेहो भवेन्नरः सहस्रावर्तपाठेन महाकालप्रियो नरः महाकालप्रसादेन सर्वसिद्धिः प्रजायते शापानुग्रहसामर्थ्यं भवतीह कलौ युगे सत्यं सत्यं न संदेहः सत्यं च गदितं मम कोटितीर्थे पठेद् विप्र महाकालः प्रसीदति प्रपठात् च रुद्रसरसि कुष्ठपीडा निवर्तते सिद्धपीठे पठेद् यो हि तस्य वश्यं भवेज्जगत् क्षिप्राकूले पठेत् प्राज्ञो धनधान्ययुतो भवेत् कालत्रयं पठेद्यश्च शत्रुनिर्मूलनं भवेत् अपमृत्युम् अपाकुर्यात् पठनाद् भैरवालये सिद्धवटस्यञ्छायायां पठते मनुजो यदि वन्ध्यायां जायते पुत्रश्चिरञ्जीवी न संशयः औखरे पठनात् सद्यो भूतपीडा निवर्तते गयाकूपे पठेद् यो हि तुष्टाः स्युः पितरस्ततः गोमत्यां च पठेन् नित्यं विष्णुलोकमवाप्नुयात् अङ्गपाते पठेद् यो हि धूतपातः प्रमुच्यते खड्गतासङ्गमे सद्यः खड्गसिद्धिमवाप्नुयात् पठेद् यमतडागेयो यमदुःखं न पश्यति नवनद्यां पठेद् यो हि रिद्धिसिद्धिपतिर्भवेत् योगिनी पुरतः पाठं महामारी भयं नहि पुत्रपौत्रयुतो मर्त्यो वृद्धकालेश्वरान्तिके पाठस्थाने घृतं दीपं नित्यं ब्राह्मणभोजनम् एकादशाथवा पञ्च त्रयो वाप्येकब्राह्मणः भोजनं च यथा साध्यं दद्यात् सिद्धिसमुत्सुकः विधिवद्भक्तिमान् श्रद्धा युक्तो भक्तः सदैव हि पठन् यजन् स्मरेश्चैव जपन् वापि यथा मतिः महाकालस्य कृपया सकलं भद्रमाप्नुयात् इति श्रीप्रकृष्टनन्दनोक्तागमे श्रीकृष्णसुदाम्नः संवादे श्रीमहाकालसहस्रनामस्तोत्रं सम्पूर्णम्।